ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र क्षन्तव्यः षड्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे अजन्तनपुंसकलिङ्गप्रकरणस्य तत्र अन्तिमः पाठः, त्रयोदशः पाठः सम्पन्नतां गतः। तस्मिन् पाठे वयं सर्वादौ तत्र ऐकारान्तेषु शब्देषु प्ररै इति शब्दस्य रूपाणि दृष्टवन्तः। तत्र प्ररि, प्ररिणि, प्ररीणि इत्यादीनि रूपाणि अस्माभिः तत्र साधितानि। तत्र एकदेशविकृतस्य अनन्यत्वात् रायो हलि इत्यनेन आत्वम् अपि भवति। अतः भ्यामादौ तत्र नाम हलादौ परतः तत्र प्रराभ्याम् इत्यादि रूपं भवति। प्रराभ्यां प्रराभिः इति। ततः तत्र नुटि तु माधवाचार्यस्य मतमपि दृष्टं। नुमचिरतृजोदुभावेभ्यः नुट्पूर्वप्रतिषेधेन इति नुटि आत्वे च प्रराणाम् इति भवति इति माधवाचार्यः कथयति। परन्तु तत्र स्वकीयम् अभिमतं सिद्धान्तपूर्वकं तत्र उक्तं। वस्तुतस्तु सन्निपातपरिभाषया नुटि आत्वं न भवति। नामी इति दीर्घः तु आरम्भसामर्थ्यात् सन्निपातपरिभाषां बाधते इति पूर्वमेव अस्माभिः प्रतिपाद्य आगतम्। अतः प्ररीणाम् इति रूपम् एव तत्र युज्यते इति तत्र ग्रन्थकारेण उक्तं। ततः औकारान्ताः शब्दाः तत्र पठिताः। तत्र सुनौ इति शब्दः अस्माभिः औकारान्तत्वेन स्वीकृतः। तत्र च तत्रापि ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यस्य प्रवृत्त्या सुनु, सुनुनि, सुनूनि इत्यादीनि एव रूपाणि भवन्ति, यानि च अस्माभिः तत्र पठितानि इति अजन्तनपुंसकलिङ्गप्रकरणम् अस्माभिः समापितं, नाम तस्य पठनम् उपसंहृतं। किञ्च तत्र अजन्तभागः सर्वोऽपि तत्र सम्पन्नः अभूत्। तत्र अजन्तपुल्लिङ्गाः शब्दाः वा भवन्तु, अजन्तस्त्रीलिङ्गाः शब्दाः वा भवन्तु, अजन्तनपुंसकलिङ्गाः वा शब्दाः भवन्तु, सर्वस्यापि सर्वविधस्यापि अजन्तभागस्य अस्माभिः तत्र विमर्शः कृतः। किञ्च प्रत्याहारसूत्रवर्णक्रमानुरोधेन एव सर्वस्मिन्नपि प्रकरणे, नाम त्रिष्वपि प्रकरणेषु अस्माभिः शब्दाः व्याख्याताः। मित्राणि, अधुना वयं हलन्ताधिकारं प्रविशन्तः स्मः। व्याख्याता तत्र कथयिष्यति, परन्तु मूलग्रन्थं यदि पश्यामः आरम्भे, तर्हि तत्र शीर्षकं भवति अथ हलन्तपुल्लिङ्गप्रकरणम् इति। तत्र अन्योन्याश्रयदोषप्रसङ्गे सुष्ठु अस्माभिः प्रत्याहारनिर्माणं ज्ञातं वर्तते। प्रत्याहारनिर्माणद्वारा एव पाणिनेः इदं भवनम् उन्नीतं भवति अथवा भवनं निर्मितं भवति इत्यपि वयं जानीमः। तस्मिन्नेव प्रत्याहारे तत्र हल् इति प्रत्याहारः अपि भवति, यच्च वयं सुष्ठुतया अवगच्छामः। वस्तुतः मुख्यतया वर्णानां धर्मद्वयम्, अज्वर्णाः, हल्वर्णाः। प्रकृतप्रकरणे अधुना हल् वर्णान् आश्रित्य अथवा
हल् प्रत्याहारे वर्णानां यः क्रमः वर्तते तं क्रमम् आश्रित्य हलन्तानां शब्दानां व्याख्यानम् अग्रे करिष्यते। वयं जानीमः हकारवर्णात् एव तत्र हल् इति प्रत्याहारस्यापि आरम्भः भवति। हयवर ल ञमगणनं झ भै ख ढ ध दबगड द ख फ छ ठ थ चट त क प श ष स ह। समीचीनं। यद्यपि तत्र हल् प्रत्याहारे वर्णाः तावत् द्विधा भवन्ति। क्षन्तव्यः, हल् प्रत्याहारे वर्णः एकधा एव, परन्तु हकारः द्विधा अस्ति। द्विधा इत्यपि न वक्तव्यं, द्विः अस्ति। हयवर्ट् इत्यत्र एकः हकारः पठ्यते, हल् इत्यत्र च अपरः हकारः पठ्यते। समीचीनं। तत्र यद्यपि अस्माभिः पूर्वं क्वचित् व्याख्यायां हकारद्वयपाठस्य प्रयोजनं किञ्चित् श्रुतं। तत्र विस्तरेण अग्रे अपि ज्ञास्यते। एतत् किमर्थमत्र वदन् अस्मि, यतोहि सर्वान् हकारान्तान् नाम हकारान्ताः ये वर्तन्ते शब्दाः तेभ्यः आरभ्य पुनः शशसर् हल् शशस्स तत्र सकारान्तानां शब्दानां निरूपणानन्तरं पुनः हकारान्ताः शब्दाः न अन्वेष्टव्याः। यतः हकारः एकः एव, परन्तु प्रत्याहारेषु नाम प्रत्याहारसूत्रेषु तस्य हकारस्य द्विः पाठस्य भवति तत्र किञ्चन प्रयोजनम्। हसि च इत्यादिषु अपि हकारः अपेक्षितः। आतोटिनित्यम् इत्यत्र अटि इति प्रत्याहारे अपि हकारः अपेक्षितः। एकत्र एव यदि हकारस्य उपदेशः क्रियेत तर्हि अटि अपि अशि अपि उभयत्रापि हकारः लभ्येत इति नास्ति, क्वचिदेकत्र एव लप्स्यते। अतः अटि अपि हसि अपि अस्य हकारस्य अन्तर्भावः भवतु, तदर्थं हकारः द्विः पठितः। अत्र तु प्रकरणे वयं हल् प्रत्याहारे तत्र हकारः द्विः अन्तर्भवति इति कृत्वा हकारान्ताः शब्दाः अपि अग्रे गत्वा द्विः पठिष्यन्ते इति नास्ति। हकारान्ताः सकृदेव पठिष्यन्ते। हकारान्तानां द्विः पाठस्य तु शास्त्रीयं भिन्नं किञ्चन प्रयोजनं भवति। तच्च तत्र तत्र अस्माभिः पठितमपि अग्रे अपि पठिष्यते, ज्ञास्यते। तत्र तत्र नाम प्रत्याहारभेदेन सः विषयः पठितः अभूत्। क्वचित् हश् पठितः, क्वचित् अश् पठितः, एवं खलु। अतः अशि अपि अन्तर्भावः भवतु हकारस्य, अटि अपि हसि अपि अन्तर्भावः भवतु, हसि अपि भवतु अटि क्षन्तव्य हसि अपि भवतु अशि अपि भवतु अन्तर्भावः इत्यर्थं तस्य द्विः प्रयोजनं वर्तते पाठस्य। परन्तु प्रकृते तु वयं हकारान्तान् शब्दान् सकृदेव पठिष्यामः। तदनन्तरं यकारान्ताः, तदनन्तरं वकारान्ताः, तदनन्तरं रेफान्ताः, एवं रीत्या हयवर्ट् इत्यादि प्रत्याहारक्रममाश्रित्य एव वयं हलन्तप्रपञ्चम् अधुना अग्रे व्याख्यास्यामः, पठिष्यामः। ससिद्धान्तपूर्वकं यथामति च तस्य अवगमनाय यत्नं करिष्यामः। यथा अजन्तेषु अजन्तपुंलिङ्गप्रकरणं महदेवप्रकरणम् अस्माभिः पठितं, तद्वत् प्रकृते अपि नाम हलन्तपुल्लिङ्गे नाम हलन्ताधिकारे अपि हलन्तपुंलिङ्गप्रकरणं यद्वर्तते तत्प्रकरणं महदेव किञ्चन प्रकरणम् अत्र भवति। नाम विशालम् इदं प्रकरणं तत्र भवति।
यतोहि विशालता अत्र कुतः नाम अत्र बहवः विधयः, बहूनि सूत्राणि, बहूनि विधानानि अस्माभिः पठिष्यन्ते, येषाम् आवश्यकता हलन्तस्त्रीलिङ्गप्रकरणे अपि भविष्यति, हलन्तनपुंसकलिङ्गे अपि प्रकरणे अपि भविष्यन्ति। बहूनां, सर्वेषाम् इति न कथयामः, यतोहि बहवः नियमाः केवलाय लिङ्गविशेषाय एव निर्मिताः भवन्ति। यथा तस्मात् छसो नः पुंसि इति नत्वं पुल्लिङ्गे एव तत्र अस्माभिः दृष्टं, तन्नत्वं न तु स्त्रीलिङ्गे दृष्टं न च नपुंसकलिङ्गे दृष्टम्। परन्तु केचन नियमाः यथा नुडागमः पुल्लिङ्गे अपि वर्तते, स्त्रीलिङ्गे अपि वर्तते, नपुंसकलिङ्गे अपि वर्तते। अतः तादृशानि कार्याणि यानि सर्वत्र प्रवर्तन्ते तादृशान्यपि अस्माभिः पठिष्यन्ते। किञ्च सर्वत्र नाम तत्तद्लिङ्गसम्बद्धं कार्यं तत्तत् प्रकरणे एव प्रवर्तते इति अपि पठनीयमेव अस्ति। सम्यक्। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमः पाठः एषः अधुना तत्र आरब्धो भवति। समीचीनं। तत्र व्याख्याता कथयति, अथ हकारान्ताः निरूप्यन्ते इति। नाम हकारान्ताः शब्दाः सर्वादौ अत्र निरूप्यन्ते, तेषां निरूपणं क्रियते। वस्तुतः अत्र हलन्ताः निरूप्यन्ते इत्यपि क्वचित् पाठः दृश्यते, अथवा तस्य पाठस्य अत्र कर्तव्यस्य औचित्यम् अस्ति इति मम पुस्तके तत्र पादटिप्पण्यां पुस्तकस्य सम्पादकः लिखति किम्, अथ हलन्ता निरूप्यन्ते इत्यत्रोचितः पाठः इति अत्र उचितः पाठः वर्तते। यतोहि अस्मिन् प्रकरणे, यतोहि प्रकरणस्य आरम्भः वर्तते, प्रकरणस्य आरम्भे सूचना देया यद्वयं हलन्तानां निरूपणम् अधुना शब्दानां क्रमशः करिष्यामः। परन्तु तदपि सत्यं, नाम व्याख्यात्रा यदुक्तं तदपि युज्यते। कुतः? यतोहि हलन्तेष्वपि किं हलवर्णम् अथवा किं व्यञ्जनम् आदाय सर्वादौ प्रथमतया पाठः नाम शब्दाः तत्र व्याख्यायन्ते इति चेत् हकारान्तान् आदाय। यतोहि इतः पूर्वमपि अस्माभिः अस्य व्याख्यातुः शैली दृष्टा एव, यत् तत्र यस्य शब्दस्य आरम्भः भवति तत्सम्बद्धं शब्दम् आदाय कथयति। अथ ऐदन्ताः निरूप्यन्ते, अथ ओदन्ताः निरूप्यन्ते, अथवा किमपि एवं रीत्या सः कथयति। अतः उभयथा अपि सङ्गतिः कर्तुं शक्या अत्र। अतः प्रकृते तत्र हल्वर्णेष्वपि हकारान्ताः सन्ति तावति ये शब्दाः, तेषां निरूपणम् अधुना अत्र भवति आरब्धम्। समीचीनं। ततः पश्यामः किं कथयति अग्रे व्याख्याता। तमेव विषयं कथयन् अस्ति, नाम वर्णक्रमः कः अत्र कथयति। अत्र वर्णसामाम्नायक्रमम् अनुसृत्य हकारान्तम् आदौ निरूपयितुमाह इति। यदि एवं कथयन् अस्ति तर्हि तु वस्तुतः आदौ इदमेव वक्तव्यं, किम्, अथ हलन्ताः निरूप्यन्ते इति। समीचीनं। नाम वर्णसामाम्नायक्रमः नाम वर्णसामाम्नायशब्दः कस्य कृते प्रयुज्यते इति चेत् प्रत्याहारसूत्राणि यानि वर्तन्ते तेषां कृते वर्णसामाम्नाय इति अस्माभिः पूर्वमपि उद्बोधनम् अथवा तेषां सम्बोधनम् अस्माभिः पठितं वर्तते, अथवा तेषाम् एषा काचित् आख्या अस्माभिः पूर्वं पठिता वर्तते। समीचीनं। कथयति हकारान्तम् आदौ निरूपयितुमाह, नाम आदौ हकारान्तशब्दाः अत्र आदौ निरूपणीयाः वर्तन्ते। तत्रापि लिह् इति शब्दः, कः शब्दः? लिह् इति शब्दः हकारान्तेषु अग्रे अस्माभिः अत्र तत्र द्रष्टव्यः वर्तते, साधनीयः वर्तते। तद्व्याजेन अन्येषामपि हकारान्तशब्दानां महती काचित् तत्र व्यवस्था
अस्माभिः ज्ञातव्या वर्तते। सम्यक् निरूपयितुमाह किमाह सूत्रमाह। सूत्रं किं वर्तते? सूत्रम् एवं वर्तते, होढः इति। वयं पश्यन्तः स्मः, त्रिपाद्याः एषः विषयः अस्ति। अष्टमाध्यायस्य द्वितीयपादस्य 31 इदं सूत्रं भवति, होढः इति। तत्र कथयति स्वयमेव व्याख्याता, हः इति षष्ठ्यन्तं, नाम ह इति व्यञ्जनं यद् वर्तते, व्यञ्जनभूतः यः हकारः, तस्य व्यञ्जनरूपस्य ह इति वर्णस्य षष्ठीविभक्तेः एकवचनान्तम् इदं भवति हः इति। सम्यक्। ततः अग्रे ढः इति अस्ति, तत्तु प्रथमान्तं वर्तते। तत्र च अकारः उच्चारणार्थकः एव वर्तते। सम्यक् कथयति, झलो झलि इत्यतः झलि इति अनुवर्तते। नाम तस्मात् सूत्रात् झलि इत्यस्य पदस्य अनुवर्तनमत्र भवति। किञ्च पदस्य अयमधिकारः अग्रे पठिष्यते, परन्तु कस्मिंश्चित् सन्दर्भे अयमधिकारः अस्माभिः चर्चितः। नाम कुतः अस्य आरम्भः भवति, क्व यावच्च अयमधिकारः गच्छति। तत्र पदस्य इति सूत्रमेव एकं वर्तते, यथा अङ्गस्य इति वर्तते तद्वत्। समीचीनं। ततः तत्र नाम पदस्य इति अधिकारः वर्तते। अग्रे कथयति, स्कोः संयोगाद्योरन्ते च इत्यतः अन्ते इत्यनुवर्तते। नाम अस्मात् सूत्रात् अन्ते इत्यस्य पदस्य अनुवृत्तिः भवति इति भावः। तदाह हस्येति, एवं खलु। तत्र सूत्रार्थः कृतः, पश्यन्तु। हस्य ढः स्यात्, नाम हवर्णः यः वर्तते तस्य हवर्णस्य स्थाने ढकारादेशः भवति झलिपदान्ते च। नाम झल्वर्णः परतः भवति, अथवा पदस्य अन्ते कश्चन वर्णः, पदस्य अन्ते अयम् अपेक्षितः हवर्णः। समीचीनम् इति तत्र हकारस्य ढकारः वर्तते, निमित्तद्वयमेव। अस्मात् हकारात् परतः झल्वर्णः अपेक्षितः, अथवा अयं हकारः कस्यचित् पदस्य अन्ते भवेत् इति। समीचीनम्। अग्रे कथयति, आम्, न च डकार एव कुतो न विहितः इति वाच्यं। यतोहि लक्ष्यं किम् अस्ति? लक्ष्यमस्ति लिड् इति रूपं साधनीयं। तत्रापि नाम पदान्ते वैकल्पिकचर्त्वेन, नाम वावसाने इत्यनेन विकल्पेन तस्य चर्त्वं करिष्यते। डकारस्य स्थाने टकारः आगमिष्यति। रूपद्वयम् अस्माकं सविधे उपलब्धं भविष्यति, लिट् इति, लिड् इति च। समीचीनम्। अतः तत्र उच्यते किमर्थमादौ ढकारः इति। तत्र आदौ एव व्याख्याता कथयन् अस्ति। नाम न च डकार एव कुतः विहितः इति वाच्यं। यतोहि आदौ अत्र ढकारः भवति, तदनन्तरं तस्य ढकारस्य स्थाने जष्ट्वं भवति, जष्ट्वेन तस्य स्थाने डकारः आगच्छति, डकारानन्तरं तत्र चर्त्वं करिष्यते। एषा प्रक्रिया सर्वापि अग्रे करिष्यते। परन्तु एतावती सुदीर्घा यात्रा कुतः? एतावती यात्रा कुतः कर्तव्या? साक्षात् ढकारविधानापेक्षया साक्षात् तत्र डकारविधानमेव खलु कर्तुं शक्यते, वा न वा? तर्हि तत्र उच्यते इति न वाच्यं। नाम पूर्वपक्षिणा यदि अयमाक्षेपः क्रियमाणः अस्ति चेदपि एवं रीत्या न वक्तव्यं। कुतो न वक्तव्यं? कथयति, वादृह इत्यत्र वक्ष्यमाणत्वात्, नाम अस्य कारणं वादृहमुहष्णुहष्णिहाम् इति सूत्रे वक्ष्यते।
सम्यक्। तत्र भवन्तः किञ्चित् अधुनैव गत्वा वादृह इति सूत्रं पश्यन्तु। सम्यक्। यदि भवन्तः मोतिलाल् बनारसीदास्तः प्रकाशनं हस्ते स्थापितवन्तः सन्ति तर्हि तत्र वादृहमुह इति सूत्रं तत्र 43-300 पृष्ठे आरब्धं वर्तते। ततः अग्रिममेव पृष्ठं यद् वर्तते 44-300 सूत्रं 300 पृष्ठं तत्र वर्तते। उपरिष्टात् भवन्तः तत्र पङ्क्तिं पश्यन्तु, आद्यां पङ्क्तिं पश्यन्तु। ततः प्राक्तनी पङ्क्तिः गतपृष्ठे आरब्धा भवति, परन्तु ततः पङ्क्तिं पश्यन्तु किं लिखितम्। अत्र भष्भावार्थम् एव होढः इति सूत्रे ढः एव विहितः, न तु डः इति तत्र समाधानं वर्तते। यत् किमर्थं साक्षात् डकारः एव न विहितः, ढकारः कुतः विहितः इति चेत् एषा पङ्क्तिः अवगन्तव्या अस्ति। तदर्थं ततः पूर्वम् इतः च आरभ्य, इतः नाम होढः इत्यतः आरभ्य तस्याः पङ्क्तेः च पूर्वं यावद्विवरणं वर्तते अथवा यावती यात्रा वर्तते, यावान् मार्गः अस्ति, सः मार्गः अस्माभिः गन्तव्यः अस्ति। तदनन्तरमेव सा पङ्क्तिः तत्र अवगता भविष्यति। यतोहि ततः पूर्वं तत्र भष्भावविधायकं सूत्रम् एकाचो बशो भष्झषन्तस्य स्थूः इति अस्माभिः अवगन्तव्यं वर्तते। तस्य सूत्रस्य सूक्ष्मतया अर्थः ज्ञातव्यः वर्तते। तस्य सूत्रे प्रत्युदाहरणानि सिद्धान्ताः तत्सर्वं सूक्ष्मतया ज्ञातव्यं भविष्यति। तदनन्तरम् अस्याः पङ्क्तेः अर्थः स्पष्टः भविष्यति। तदनन्तरं च वयं किमर्थं होढः इत्यनेन ढकारः एव विहितः, साक्षात् डकारः एव कुतो न विहितः इत्यत्र सूत्रकारस्य ऋषेः किं स्वातन्त्र्यं वर्तते इति विषयः तत्र गत्वा स्फुटः भविष्यति। अतः एव व्याख्याता अपि अधुनैव अध्येता अधिकं भारं मस्तिष्के स्वीकृत्य आरम्भे एव दिग्भ्रान्तः न स्यात् इति एतदर्थम् उक्तवान्। यदि सद्यः लिह् लिड् इति नाम लिट् लिड् इति रूपद्वयसाधनवेलायां भवतां मनस्सु एषा शङ्का कदाचित् उत्पन्ना यत् प्रकृते यः वर्तते हकारः तस्य स्थाने ढकारविधानं कृत्वा ततः जष्टुं ततः चर्तुम् इत्यादिकं विधाय तदनन्तरं लिड् लिट् इति रूपद्वयप्राप्तेः अपेक्षया तत्र नाम एवं रीत्या रूपद्वयस्य प्राप्तेरपेक्षया साक्षात् डकारविधानमेव भवतु, ढत्वं कुतः इति प्रश्नः यदि अधुना भवतां मनसि जायमानः वर्तते, उत्पद्यमानः वर्तते, तर्हि तत्र भवन्तः किञ्चित् तिष्ठन्तु। वादृहमुहुषुणुषणिहामिति सूत्रव्याख्यावसरे मूले एव अयं विषयः तत्र परिस्फुटः भविष्यति इति। नाम मूलमाश्रित्य व्याख्याने स्फुटः भविष्यति इति भावः। सम्यक्। अत्र वस्तुतः एषा युक्तिः तत्र प्रौढमनोरमा-ग्रन्थे अपि वर्तते, नागेशस्य शेखरग्रन्थे अपि वर्तते। तत्र नागेशः कथयति, डस्तु न विहितः झषन्तत्वाभावेन भष्भावाप्राप्त्या दृढित्याद्यसिद्धेः इति तदेव। तस्य अपि नागेशस्यापि पङ्क्तिः अथवा नागेशेनापि तत्र साक्षात् डकारविधानं न युज्यते इत्येतन्निमित्तं यत् समाधानं प्रदत्तं वर्तते तस्य समाधानस्यापि स्पष्टीकरणम् अस्माकम् अनुपदमेव अग्रे वादृह इत्यादिसूत्रपठनसमये तद्व्याख्यानसमये स्पष्टीकरणं तद् उपलब्धं भविष्यति। अतः सद्यः बुद्धौ
अत्र साक्षात् डकारः न विधेयः, यतः अग्रिमप्रक्रियायां हकारस्य ढकारापेक्षा वर्तते, नाम हकारस्य स्थाने ढकारः एव भवतु इत्येवं रीत्या तत्र काचित् अस्माकम् अपेक्षा वर्तते। इत्येवं विषयं मनसि कृत्यैव अस्माभिः अत्र अग्रे प्रवर्तितव्यं स्यात्। समीचीनम्। अतः साक्षात् उक्तवान् वादृः इत्यत्र वक्ष्यमाणत्वात्, तत्र कथयिष्यामि इति भावः। अग्रे कथयति पदान्तत्वादिति। मूले उक्तं खलु सूत्रार्थः यः उक्तः, नैव सूत्रार्थस्तु सम्पन्नः। अग्रे प्रक्रियां कथयन्नस्ति। नाम कथयति हल्ङ्या इति सुलोपः, नाम यः कोऽपि हकारान्तः शब्दः भवद्भिः स्वीकृतः वर्तते, तस्य हकारान्तात् परतः विद्यमानस्य यः सुप्रत्ययः भवति तस्य लोपः भविष्यति। एवं खलु। केन? हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् यच्च सूत्रं विस्तरेण अस्माभिः पठितं। समीचीनम्। तदेव व्याख्याता अपि कथयति सुलोपे सति प्रत्ययलक्षणमाश्रित्य झल्परत्वात् चेत्यपि बोध्यम् इति। एवं खलु। लिह् इति शब्दः स्वीकरिष्यते। लिह् इति शब्दः कथं सिद्ध्यति इति तु अग्रे इतोपि चर्चा करिष्यते। एवं खलु। परन्तु नाम सु इत्यस्य लोपः भवति केन? हल्ङ्याभ्यः इत्यनेन। ततः प्रत्ययलोपे प्रत्ययलक्षणं, नाम सः लुप्तः प्रत्ययः यः तदाश्रितं तत्र अङ्गकार्यं भवत्येव। अतः सः तत्र परतः यदा लभ्यते तदा झलपरकत्वं परतः लभ्यते खलु। झलपरकत्वं यदि अस्ति तदा अधुना अस्य हकारस्य स्थाने ढत्वम् अपि, नाम ढकारादेशः अपि होढः इत्यनेन सूत्रेण भवितुम् अर्हत्येव इति भावः। समीचीनम्। ततः कथयति लिडिति। मूले उक्तं खलु हल्ङ्याभ्यः इति सुलोपः लिडिति। नाम मूलशब्दः कथमस्ति? लिह्, सुप्रत्ययः, तस्य लोपः प्रत्ययलक्षणत्वेन सकारपरकत्वम् आश्रित्य, अर्थात् झल्परकत्वम् आश्रित्य लिह् इत्यत्र हकारः यः वर्तते तस्य स्थानस्य ढकारादेशः इति भावः। समीचीनं। तर्हि लिढ् इति स्थितिः जायते। कथं? नाम अत्र यः शब्दः स्वीकृतः वर्तते लिह् इति, तस्य निर्माणं कथं भवति इति प्रसङ्गानुरोधेन किञ्चित् तत्र व्याख्याता कथयन् अस्ति। तच्च आवश्यकमपि अस्ति। कथयति लिह् आस्वादने क्विप् इति। तत्र क्विप् प्रत्ययः क्विच्च इति कृत्सु पठिष्यते अस्माभिः। अर्थात् कृतप्रत्ययाः अग्रे ये कृदन्तप्रकरणे अस्माभिः पठिष्यन्ते कृतप्रत्ययाः, तेषु कश्चन क्विप् इत्यपि प्रत्ययः भवति। सर्वलोपः अस्य भवति वयं जानीमः, यतोहि क्विप् प्रत्ययस्य श्रवणम् अथवा पठनम् अस्माकं प्रथमतया जायमानम् अस्ति इति तु नास्ति। अजन्ताधिकारे तत्र कुमारी इत्यादि शब्दनिरूपणावसरे अथवा स्थलान्तरे अपि क्विपः विषये अस्माभिः तत्र प्रभूतं श्रुतं वर्तते। किञ्च अयं यः क्विप् वर्तते सः क्विप् तत्र कर्तृर्थे भवति। अन्येपि अर्थाः स्युः, अन्येषु अपि अर्थेषु भवति एव, कर्तृर्थे भवति। तर्हि पश्यन्तु किं कथयति व्याख्याता लिह् आस्वादने क्विप् इति। नाम एकः धातुः वर्तते लिह् आस्वादने इति। नाम आस्वादनं तस्य अर्थः भवति। लेढि लीढः लिहन्ति इत्यादीनि अस्य क्रियापदानि भवन्ति। नाम लट्लकारे, परन्तु प्रकृते तु वयं शब्दरूपं साधयितुं यत्नं कुर्वन्तः स्मः। वा न वा? तन्नाम लिह् इति धातोः क्विपि सति, क्विपः तु सर्वलोपः भवति इति प्रसिद्धः विषयः वयं जानीमः।
पकारस्य इति संज्ञा, ककारस्य इति संज्ञा, इकारस्य इति संज्ञा, वेरप्रकृतस्य इत्यनेन वकारस्यापि इति संज्ञा, परन्तु कृत् प्रत्ययः सः इति कृत्वा कृत्तद्धितसमासाश्च इत्यनेन तत्र कृदन्तत्वात् लिह इत्यस्य प्रातिपदिकसंज्ञा भवति। प्रातिपदिकत्वात् शब्दस्वरूपमिदं सिद्धं भवति, किञ्च सुबुत्पत्तेः कृते अर्हं भवति, अतः सुबुत्पत्तिः भवति। अतः लिहसु इति अयं विषयः असकृतपूर्वं चर्चितः वर्तते, अत्र किञ्चित् उक्तः तावदेव। अग्रे कथयति हल्ङ्यायनसुलोपः इति, तदेव नाम हल्ङ्यायनसुलोपः भवति। तदनन्तरं हस्य ढत्वे, हकारस्य ढत्वं भवति, लिढ् इति लभ्यते। प्रत्ययलक्षणत्वेन सुप्रत्ययः परतः भवत्येव, अतः एव सुप्रत्ययः तत्र, नाम अतः एव तत्र ढत्वं भवति खलु। अतः कथयति हकारस्य ढत्वं भवति वावसाने, नाम का स्थितिः जाता, लिढ् इति, वावसाने इति चर्त्वविकल्पः इति भावः। परन्तु हस्य ढत्वे, ढकारादपि पूर्वम् अत्र जष्ट्वं कर्तव्यं, यच्च मूले उक्तं वर्तते तन्न विस्मर्तव्यं। जष्ट्वम् इति भवन्तः पश्यन्तः स्युः। झलान् जषोन्ते इत्यनेन सूत्रेण अत्र विद्यमानस्य ढकारस्य डकारः भवति। तदनन्तरं चर्त्वविकल्पः, रामात् रामाद् इत्यादिषु यथा अस्माभिः विकल्पेन रूपद्वयं साधितं, तद्वत् प्रकृते अपि चर्त्वविकल्पे सति तत्र लिट् लिड् इति रूपद्वयं प्रथमाविभक्तेः एकवचने सिद्धं भवति। समीचीनं। द्विवचने कथयति लिहौ इति, एवं किल, पदान्तत्वं नास्ति, झलपरकत्वं नास्ति, अतः हकारः तथैव तिष्ठति, हकारस्य स्थाने यत्किमपि परिवर्तनं न भवति। लिहौ, लिह औ लिहौ इति रूपं भवति। ततः लिहः बहुवचने जसि परतः तस्य अस् अवशिष्यते, लिहः इति सिद्धं भवति। द्वितीयाविभक्तेः एकवचने अम् इति प्रत्ययः भवति, लिह अम् लिहम् इति सिद्धं भवति। ततः द्वितीयाद्विवचने पुनः पूर्ववदेव लिहौ इति सिद्ध्यति। एवं खलु। ततश्च लिहः इति द्वितीयाविभक्तेः बहुवचने रूपं भवति, लिहः इति, वा न वा। तृतीयाविभक्तेः एकवचनस्य रूपं तत्र मूले प्रदत्तं वर्तते, लिहा, एवं खलु। तत्र टा प्रत्ययः भवति, टा इत्यस्य आ इति अवशिष्यते, अतः लिहा इति रूपं तत्र सिद्धं भवति। समीचीनं। द्वितीयाविभक्तेः एकवचने अम् इत्यस्य तु लोपः न भवति, यतः हल्ङ्याभ्यः इत्यस्य तत्र वृत्तिः न भवति, अतः एकवचने तु भवति। सम्यक्। तृतीयाविभक्तेः द्विवचने तत्र रूपम् अस्ति उच्यमानं, किं, लिड्भ्याम् इति। समीचीनं। तत्र कथयति किं, स्वादिष्व सर्वनामस्थाने इति पदत्वात् झलान् जषोन्ते इति जष्ट्वमिति भावः इति। एवं खलु। स्वादिष्व सर्वनामस्थाने पूर्वं पठितं वर्तते, अतः लिह इत्यस्य पदत्वं भवति। अत्र भसंज्ञा अपि नास्ति, यया पदसंज्ञायाः बाधः क्रियते। तृतीया एकवचने तु भसंज्ञायाः पदसंज्ञायाः बाधः क्रियते, अतः तत्र तत्र इदं किम् इत्युच्यते, पदत्वाभावात्, तत्र झलपरकत्वाभावात् च ढत्वं न भवति इति भावः। एवं किल। द्विवचने तत्र पदत्वं भवति इति कृत्वा जष्ट्वं, नाम तत्र जष्ट्वमपि भवति, नाम होढः इत्यपि भवति, होढः इति ढत्वानन्तरं तत्र जष्ट्वेन डकारः अपि लभ्यते, लिड्भ्याम् इति च रूपं तत्र सिद्धं भवति। तत्र उक्तम् इत्यादि, नाम इत्यादीनि इमानि रूपाणि अन्यानि अपि अत्र साधनीयानि इति भावः।
तर्हि इत्यादिशब्देन तदेव तृतीयाद्विवचनतः अनन्तरं यानि रूपाणि सन्ति तान्यपि यथा लिड्भिः, यथा लिड्भ्यां साधितं तथा लिड्भिः, नाम तत्रापि भकारादिः प्रत्ययः परतः वर्तते, अत्रापि भकारादिः प्रत्यय एव परतः वर्तते। एवं किल। लिहे एवं खलु। लिहे इत्यत्र तदेव भत्वं भवति इति कृत्वा पदकार्याणि न भवन्ति। लिहे तावदेव। द्विवचने लिड्भ्यां, बहुवचने लिड्भ्यः, बहुभ्यस्प्रत्ययः भवति अतः लिड्भ्यः इति भवति। पञ्चमी विभक्तेः एकवचने लिहः तावदेव। यथा भत्वं भवति, भत्वात् पदाश्रितानि कार्याणि न भवन्ति। द्विवचने लिड्भ्यां, बहुवचने लिड्भ्यः, षष्ठीविभक्तेः एकवचनस्य रूपम् अस्ति लिहः। तत्रापि तत्र लिह इत्यस्मात् शसि सति क्षन्तव्यः, ङसि प्रत्यये परतः लिहस् सस्य ऋत्वविसर्गे सति लिहः इति प्रयोगः सिद्धः भवति। एवं खलु। द्विवचने लिहोः ओसि परतः इदं रूपं, बहुवचने आम् परतः भवति, नुटः अवकाशः अत्र नास्ति निमित्ताभावात्, अतः लिह आम् लिहाम् इति च रूपं तत्र सिद्धं भवति। ह्रस्वान्तं नद्यन्तम् आबन्तं वा लिहशब्दस्य नास्ति, अतः नुटः प्रसङ्गः एव अत्र नास्ति, लिहाम् इति च सिद्ध्यति। समीचीनं। ततः सप्तमी विभक्तेः द्विवचने नैव एकवचने तु लिहि इति भविष्यति। लिह ङि लिहि, तत्र विशेषः नास्ति, अतः व्याख्यात्रा तद्रूपं न दत्तं। द्विवचने ओसि परतः तु पूर्ववदेव लिहोः इति रूपं भवति। बहुवचने तत्र प्रयोगः भवति लिट्सु। अत्र कश्चन प्रक्रियागतः विशेषः अस्ति, अतः कथयति अग्रे। लिहसु इति स्थिते तन्नाम सु इत्यत्र सुप् इति प्रत्ययः, न तु प्रथमाविभक्तेः एकवचनमिदं, परन्तु सप्तमी विभक्तेः बहुवचने सुप् इति प्रत्ययस्य अनुबन्धविनिर्मुक्तस्य सु इत्यस्य अत्र ग्रहणं वर्तते। अनुबन्धः नाम प इति इतसंज्ञकः यः तत्र वर्तते सः अनुबन्धः इति उच्यते, तस्य लोपः अस्ति। इतसंज्ञकस्य अन्यन्नाम अनुबन्धः इति भवति इति वयं जानीमः। कथयति सु इति स्थिते हस्य ढः समीचीनं, केन ओढः इत्यनेन सूत्रेण, तस्य जष्ट्वेन डः सम्यक्। लिढ सु कथयति खरिच इति चर्त्वस्य असिद्धत्वात्। एवं खलु रूपद्वयं साधनीयं, लिट्सु लिट्सु। खरिवरजलाञ्चरः स्युः इति खलु वदामः वयं। नाम तत्र लिड् सु इत्यवस्थायां डकारस्य टकारः खरिच इत्यनेन कर्तव्यः, परन्तु तत्र उच्यते खरिच इति चर्त्वस्य असिद्धत्वात्, नाम खरिच इत्यनेन यच्चर्त्वं क्रियते तस्य चर्त्वस्य असिद्धत्वात्। ततः प्रागेव खरिच इत्यतः पूर्वमेव डह्सि धुट् इति धुडागमः तत्र भवति। डात् परस्य सस्य धुड्वा स्यात् इति वयं जानीमः, नाम विकल्पेन धुड् भवति इति भावः। डात् परस्य सस्य धुड्वा स्यात् इत्युच्यते। तर्हि तत्र लिड् सु इत्यवस्थायां यः सु इति वर्तते तस्य सकारस्य धुडागमः भवति। का स्थितिः जायते? लिह क्षन्तव्यः लिड् ध सु कथयति ततो डत्वस्य चर्त्वेन टः, तदनन्तरं डत्वेन तदनन्तरं डस्य चर्त्वेन टः, नाम यः डकारः वर्तते लिड् ध स इत्यवस्थायां तस्य डकारस्य स्थाने टकारः आगच्छति। लिट् ध सु इति स्थितिः जायते। लिट् ध सु इत्यवस्थायाम् अग्रे कथयति धुटश्चर्त्वसम्पन्नस्य तकारस्य, नाम अत्र यः धकारः वर्तते खलु धुटः धकारः, लिट् ध सु
इत्यवस्थायां धुटः यः धकारः तस्यापि चर्त्वं भवति खरिच इत्यनेन। तकारः लभ्यते खलु। कथयति धुटश्चर्त्वसम्पन्नस्य तकारस्य असिद्धत्वात्। एवं खलु, तस्य चर्त्वेन तकारः यदा आगच्छति तदा का स्थितिः जायते? लिट्तसु लिट्त्सु किं रूपं? लिट्त्सु इति रूपम् अस्माकं सविधे लब्धं भवति। कथयति नाम लिट्त्सु इति रूपं तु सिद्धम्। अत्र अन्यः विचारः कः नाम धुटः चर्त्वसम्पन्नस्य तकारस्य असिद्धत्वात् चयो द्वितीया शरिपौष्करसादिति वाच्यम् इति न भवति। नाम इदानीं कश्चन वदेत् लिट्त्सु इत्यवस्थायां यः चै प्रत्याहारस्थः वर्णः वर्तते तकारः, तस्य तकारस्य तस्य द्वितीयः वर्णः थकारः भवेत्। लिट्त्सु लीटत्सु इति प्रयोगः अत्र स्यात्। चयो द्वितीया शरिपौष्करसादेरिति वाच्यम् इति वार्तिकस्य अत्र प्रवृत्त्या। तर्हि तत्र उच्यते इति न भवति। कुतः? चर्त्वसम्पन्नः यः तकारः नाम धकारस्य स्थाने खरिच पुनः खरिच इत्यनेन यः तकारः लब्धः भवति। पुनः नाम एकवारं डकारस्य स्थाने चर्त्वं भवति, ततश्च धकारस्य चर्त्वेन तकारः भवति इति द्वितीयवारं यदा वयं नाम खरिच इत्यस्य अस्मिन्नेव उदाहरणे वर्णान्तरस्य चर्त्वं विधातुं प्रयोगं कुर्मः तदा तस्य चयो द्वितीया शरिपौष्करसादेरिति वाच्यम् इत्यस्य मते असिद्धत्वं भवति। चयो द्वितीया इति वार्तिकं तु तत्र धकारमेव पश्यति, तकारं न पश्यति। धकारश्च चै प्रत्याहारे न अन्तर्भवति, तकारः एव चै प्रत्याहारे अन्तर्भवति। अतः अत्र चयप्रत्याहाराभावात् नाम असिद्धत्वकारणात् इदं सर्वं लभ्यते। चैप्रत्याहारे तस्य अन्तर्भावः नास्ति इति कारणात् चयो द्वितीया शरिपौष्करसादेरिति वाच्यम् इत्यस्य प्रवृत्तिः अत्र न भवति इति तत्र स्पष्टतया उक्तम्। कथयति न पदान्तात् इति तकारस्य ष्टुत्वं न एवं खलु। नाम इदानीं लिट्त्सु इत्यत्र स्तोः ष्टुनाष्टुः, यद्यपि ष्टुनाष्टुः इत्येव सूत्रं, परन्तु तत्र स्तोः इत्यस्य अनुवर्तनं खलु भवति। अतः स्तोः ष्टुनाष्टुः इत्यनेन सूत्रेण तत्र लिट्त्सु इत्यत्र यः तकारः वर्तते तस्य स्थाने ष्टुत्वं स्यात्। यतः ष्टुना योगः वर्तते, टवर्गप्रथमः तस्य स्थाने आगच्छेत्, लिट्त्सु इति स्यात् अनिष्टं रूपं। परन्तु तदिदं रूपं न सम्भवति। कुतः? यतोहि न पदान्ताट्टोरना इति नाम पदान्तात् परतः यदि नाम पदान्तात् टवर्गात् परतः यदि स्तुः भवति तस्य स्तोः स्थाने ष्टुत्वं न भवति इति निषेधः अस्माभिः पूर्वम् उक्तः वर्तते। प्रकृते च लिट्त्सु इति प्रयोगे लिट् इति पदं वर्तते। कुतः? स्वादिष्वसर्वनामस्थाने इति नाम सुबन्तत्वात् पदत्वं नास्ति, स्वादिपरकत्वात् पदत्वं वर्तते। अतः तत्र पदस्य अन्ते अत्र लभ्यते अयं टकारः। अतः ततः परतः विद्यमानस्य तकारस्य ष्टुत्वमपि न भवति। अतः धुटः पक्षे लिट्त्सु इत्येव रूपं भवति इति भावः। समीचीनं। किञ्च प्रकृते तत्र यस्मिन् पक्षे धुडागमः न भवति तस्मिन् पक्षे अपि रूपम् अत्र चर्च्यमानं वर्तते। किं? लिट्त्सु मूले अपि इदं रूपद्वयम् उक्तमेव वर्तते। तदेव व्याख्याता कथयति धुडभावे रूपं नाम यस्मिन् पक्षे धुडागमः न भवति तस्मिन् पक्षे इदं रूपम् अस्माभिः अत्र ज्ञेयं ज्ञातव्यम् इति भावः। एवं खलु। कथयति धुडभावे रूपं हस्य ढः नाम लिहसु इत्यवस्थायां हकारस्य ढकारः लिढसु, तदनन्तरं तस्य जष्ट्वेन डः नाम झलां जषन्ते इत्यनेन तस्य स्थाने ढकारस्य डकारः भवति। लिडसु तस्य चर्त्वेन टः
तस्य डकारस्य खरिच खरिपरझलां चरः स्युः इति नियमानुसारेण चर्त्वं भवति, टकारः एव लभ्यते। अतः लिट्सु लिट्सु इति रूपं तत्र भवति सिद्धम्। समीचीनं। ततः तत्र एवञ्च लिह इति शब्दसम्बद्धः विचारः अत्र कृतः, परन्तु अस्मिन् सन्दर्भे इतोपि पङ्क्तिद्वयं कथयन् अस्ति। अस्तु पश्यामः। नाम तस्य चर्त्वेन टः इत्युक्तं खलु। कथयति तस्य असिद्धत्वात् चयोद्वितीयाः इति नाम टकारः चै प्रत्याहारे अन्तर्भवति खलु, अतः तस्य स्थाने तस्य द्वितीयः स्यात्। कः सः? ठ। एवं खलु। तर्हि लिट्सु इति रूपं स्यात्, तत्तु अनिष्टं। परन्तु अत्र उच्यते खरिच इति चयोः द्वितीयाशरीपौष्करसादेर्वाच्यम् इत्यस्य दृष्टौ असिद्धं भवति। तच्च असिद्धत्वम् अष्टाध्यायीक्रमानुरोधेन विस्तरेण अस्माभिः पूर्वं सन्धिप्रकरणे ज्ञातमेव अस्ति। तत्र च प्रकरणानुरोधेन सन्दर्भानुरोधेन च पूर्वं चर्चितमेव अस्ति। यतः वयं जानीमः चयोद्वितीयाशरीपौष्करसादेर्वाच्यमिति वार्तिकं त्रिपाद्यां पूर्वत्वं भजते, चर्त्वं तु परत्वं भजते। एवं चर्त्वं तु परत्वं भजते। अतः पूर्वं प्रति परशास्त्रस्य असिद्धत्वं तत्र त्रिपाद्यां भवति इति कारणात् तत्र टकारस्य तस्य द्वितीयः ठकारः न भवति इति अग्रे कथयति। न पदान्तात् इति सस्य नष्टुत्वमिति भावः। नाम पुनः अपि अत्र यदि नाम वस्तुतः ष्टुनाष्टुः इत्यस्य निमित्तानि सन्ति, लिट्सु इत्यवस्थायाम् एव निमित्तानि अत्र पर्याप्तानि दृश्यन्ते। तथापि प्रकृते तन्नाम न पदान्तात् इति सूत्रस्य प्रवृत्तिः द्वारा, नाम इति सूत्रस्य प्रवृत्तिद्वारा तत्र ष्टुत्वं न भवति। अन्यथा लिट्षु इति रूपम् अनिष्टं भवति स्म। अतः न पदान्तात् इत्यनेन, नाम यतोहि स्वादिषु सर्वनामस्थाने इत्यनेन पदत्वम् अस्ति एव लिड् इत्यस्य अथवा लिट् इत्यस्य। अतः लिट्सु इति रूपं तत्र भवति सिद्धम्। समीचीनम्। इति लिह धातोः विषये अस्माभिः कश्चन विशेषः आम्, अत्र सम्बोधनम् अस्माभिः नोक्तमिति चिन्तयामि। सरलमेव अस्ति। यथा प्रथमा सिद्धा तद्वदेव सम्बोधनमपि अस्ति, भेदः एव नास्ति। सम्बोधनप्रथमाविभक्तेः एकवचने अपि भेदः नास्ति। तत्र हेलिट्, हेलिड्, हेलिहौ, हेलिहः इति एवं रीत्या अत्र सम्बोधने रूपाणि अस्माभिः अवगन्तुं शक्यानि। सम्यक्। अयं कश्चन विशेषः प्रथमे अत्र धातौ अस्माभिः लक्षितः दृष्टः। अतः तत्र अग्रे इदानीम् अस्माभिः सर्तव्यं वर्तते। नाम अग्रे शब्दाः कीदृशाः सन्ति उच्यमानाः तद्विषये अस्माभिः द्रष्टव्यं वर्तते इति भावः। हकारान्तेषु इतोपि विचाराः सन्ति अवशिष्टाः। नाम एकः हकारान्तः शब्दः ज्ञातः चेत् तदिदं पर्याप्तं न भवति। अत्र हकारान्तेषु शब्देषु इतोपि काचित् महती व्यवस्था अस्माभिः अग्रे ज्ञातव्या वर्तते। अस्तु, तदर्थं तत्र अधुना वयम् अग्रे पठामः। व्याख्याता किं कथयन्नस्ति इति पश्यामः। कथयति द्रुहधातोः क्विबन्तात् सुलोपे। इदानीं द्रुहधातुः वर्तते, एवं खलु। तस्मात् धातोः कीदृशात्? क्विबन्तात्। समीचीनं। क्विप् प्रत्ययः कर्तृर्थे भवति। दृश्यति इति द्रुः, दृश्यति इति तत्र अस्माभिः रूपं साधयिष्यते। प्रकृते
द्रुः इति नास्ति, क्षन्तव्यः, दुह् इति वर्तते। तत्र धुग् धुक्, आदौ धुक् तदनन्तरं धुग् इति एवं रीत्या रूपद्वयं प्रथमाविभक्तेः एकवचने अस्माभिः तत्र साधनीयं वर्तते। समीचीनम्। अयमपि तत्र हकारान्तः एव धातुः, परन्तु लिह धातुः तु लकारान्तः आसीत्, अयं तु लकारान्तः नास्ति। अयं तु लकारादिः लिह धातुः आसीत्, अयं तु लकारादिः नास्ति, अयं तु दकारादिः वर्तते। तत्र तदेव क्षन्तव्यः। धुक् धुग् दुहौ दुहः, दुहं दुहौ दुहः इत्यादीनि रूपाणि अस्माभिः अग्रे निर्मास्यन्ते। कथयति द्रुहधातोः कुविन्तात् सुलोपे दुह् इत्यत्र ढत्वे प्राप्ते, नाम दुह् इति धातुः यः वर्तते तस्मात् क्विप् प्रत्ययः क्रियते। क्विप् इति कृत्, कृत्तद्धितसमासाश्च इत्यनेन कृदन्तस्य अस्य दुह् इत्यस्य तत्र तन्नाम प्रातिपदिकत्वं सम्पद्यते। कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकत्वाच्च तत्र तदेव सुलोपे कथयति व्याख्याता। कुय्वन्तात् सुलोपे नाम सोः लोपे सति दुह् इत्यत्र ढत्वे प्राप्ते, नाम तत्र दुह् इत्यस्य यः हकारः वर्तते तस्य ढत्वम् अत्र सम्प्राप्तं भवति। ढत्वे प्राप्ते ढत्वं क्वचित् अपवदति इति। नाम प्रकृते ढत्वं यद् वर्तते तद्ढत्वम् अपवादत्वेन तिष्ठति इति। नाम तस्य अपवादः, नाम ढत्वस्य अपवादस्य विधानम् अग्रे अत्र उच्यमानं वर्तते। तर्हि किं तद् विधानं, किञ्च तत् सूत्रं, तद् अत्र अस्ति उच्यमानं। सूत्रमस्ति तत्र पुनः वदामि, दादेर्धातोर्घः इति भवति सूत्रम्। सम्यक्। अत्र सूत्रस्य पदच्छेदः सर्वादौ द्रष्टव्यः वर्तते। अपि च वयं कस्यां स्थितौ स्मः, दुह् सु इत्यत्र खलु अयं विचारः प्रचलति। यतः कुदन्तात् सुबुत्पत्तिः अत्र अस्माभिः कर्तव्या च। यद्यपि अग्रे इतोपि अस्मिन् विषये कथनीयमस्ति, वक्तव्यमस्ति, व्याख्याता अपि कथयिष्यति, वयं द्रक्ष्यामः। भवतु नाम कथयति होढः इत्यतः हः इति षष्ठ्यन्तम् अनुवर्तते इति। एवं खलु, होढः इत्यस्मात् सूत्रात् हः इति षष्ठ्यन्तस्य अत्र अनुवर्तिः भवति। कथयति झलि इति पदस्य इति अन्ते इति च पूर्ववद् अनुवर्तते इति। नाम अत्रापि तत्र झलि इत्यस्य पदस्य अनुवर्तनं भवति, पदस्य इत्यस्य अनुवर्तनं भवति। एवं खलु। किञ्च धातोः इति आवर्तते, नाम धातुः यः सूत्रे पठितः वर्तते, धातोः तस्य आवृत्तिः भवति इति भावः। समीचीनं। तत्र मया पदच्छेदः न उक्तः। तत्र दादेः इति यत् पदं वर्तते तत् षष्ठ्यन्तं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं पदं भवति। सम्यक्। ततः द्वितीयं पदं भवति धातोः इति। धातोः इति धातु इति शब्दस्य पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः एकवचनान्तं भवति। एवं किल। घः इति तु वर्तते यत्पदं तत्तु प्रथमान्तमेव वर्तते, नाम प्रथमाविभक्तेः एकवचनान्तम् एव तत्पदं वर्तते इति भावः। समीचीनं। घः इति तु अन्तिमं पदं प्रथमान्तम् अत्र भवति। अस्तु, किं कथयति व्याख्याता। धातोः इति आवर्तते, नाम धातोः इति यत् सूत्रं वर्तते तस्य अत्र नाम नैव
सूत्रे यद् धातोः इति पदं वर्तते तस्य आवर्तनं भवति, नाम वारद्वयं तत् पठ्यते इति भावः। कथयति, एकं धातुग्रहणम् अवयवषष्ठ्यन्तम् इकारे अन्वेति धातोः अवयवस्य हस्येति इति। अत्रैव नाम तदेव सूत्रार्थः कथं कथं जायमानः वर्तते इत्येतस्य विषयस्य अत्रैव पूर्णतया स्पष्टता कर्तव्या। नाम आवृत्तिः कृता, नाम धातोः इति यद्वर्तते तस्य वारद्वयेन अत्र पठनं क्रियते। तत्र एकः यः वर्तते अथवा एकं धातुग्रहणं यद् वर्तते तदेव उच्यते एकं धातुग्रहणम् अवयवषष्ठ्यन्तं किमन्तम् अवयवषष्ठ्यन्तं नाम यत्र षष्ठीविभक्तिः वर्तते सा वस्तुतः षष्ठीस्थाने योगः इत्यस्मिन् अर्थे नास्ति, परन्तु अवयवषष्ठी तत्र वर्तते इति भावः। तथेति धातुग्रहणम् अवयवषष्ठ्यन्तं हकारे अन्वेति, नाम हकारे तस्य अन्वयः वर्तते हस्य इति। नाम धातोः यः हकारः वर्तते तस्य हकारस्य इत्यर्थः हस्य इति। अग्रे कथयति, दादेरित्येतत्तु धातोः इत्यत्र सामानाधिकरण्येन अन्वेति। एवं खलु, दादेः इति पदं धातोः इत्यत्र सामानाधिकरण्येन अन्वेति। तर्हि मया पूर्वं विभक्तिभेदः यदि उक्तः तर्हि तन्न युज्यते। प्रकृते उभयत्रापि समाना एव विभक्तिः अत्र ज्ञातव्या। दादेः इत्यविषष्ठ्यन्तं धातोः इत्यविषष्ठ्यन्तम् एवं खलु। दादिः इत्यत्र विग्रहः वर्तते, तद् अग्रे व्याख्यातः स्वयमेव वक्ष्यते इति कृत्वा मया सद्यः एतावता सः विग्रहः नोक्तः। कथयति, दादेः इत्येतत्तु धातोः इत्यस्य सामानाधिकरणेन अन्वेति दः आदिर्यस्य इति बहुव्रीहिः। एवं खलु, दादिः इत्यस्य विग्रहः कथं ज्ञातव्यः, दः आदिः यस्य सः दादिः इत्येवं रीत्या। अग्रे कथयति, धातोः इति द्वितीयं धातुग्रहणं नाम वारद्वयं न अर्थात् धातु इति शब्दः वारद्वयं तत्र पठनीयं खलु। तर्हि तत्र उच्यते धातोः इति द्वितीयं धातुग्रहणं, द्वितीयं यद् धातुग्रहणं वर्तते तत्तु धातोरुपदेशकालं लक्षयति इति। एवं खलु, नाम धातोः उपदेशकालः यः वर्तते, उपदेशावस्थायां धातोः यत् स्वरूपं वर्तते तादृशधातोः ग्रहणं कारयति इति भावः। एवं किल, ततः कथयति ततश्च फलितमाह, नाम यत् किं फलितं तर्हि, नाम सूत्रार्थः कः इति तस्य अर्थः कथयति। किम् उपदेशे इत्यादिना, उपदेशे दादेर्धातोर्हस्य घः स्यात् पदान्ते च, एवं खलु इति सूत्रार्थः भवति। उपदेशे दादोर्हस्य घः स्यात् झलिपदान्ते च इत्युच्यते तत्र। अग्रे कथयति, उपदेशे इत्यादिना ततश्च फलितमाह, नाम किं फलितम्, उपदेशे त्वित्यादिना इति कथयति। धातुपदेशकाले योदकारादिभिः धातुः तदवयवस्य हस्य इत्यर्थः इति कथयति। मूले सूत्रार्थः कृतः आदौ सः द्रष्टव्यः। उपदेशे दादेर्धातोः हस्य घः स्यात् झलिपदान्ते च, तत्र उपदेशे इत्यस्य अर्थः उच्यमानः वर्तते धातुपदेशकाले यो दकारादिर्धातुः, किं नाम धातोः उपदेशसमयः नाम मूलावस्था यः दकारादिः धातुः तदवयवस्य हस्य इत्यर्थः, नाम तद अवयवः यः हकारः वर्तते तस्य स्थाने
अत्र घादेशः भविष्यति। कथयति आवृत्तधातुग्रहणलब्धोपदेशग्रहणस्य प्रयोजनं पृच्छति इत्यतः अग्रे द्रक्ष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च दादेर्धातोर्घः इत्यस्य सूत्रस्य एतावता तत्र सूत्रं सूत्रार्थः च अस्माभिः पठितः वर्तते। इतः अग्रिमं विवरणम् अत्र अस्माभिः इतः अग्रे पठिष्यते। नमः सर्वेभ्यः श्रोतृभ्यः। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अयं प्रथमः पाठः अस्माकं क्रमे सम्पन्नः भवति। क्षन्तव्यः हलन्तपुल्लिङ्गप्रकरणस्य